नमो नमः सर्वेभ्यो सुप्रभातम्। एका एव कथा सम्भाषणशिबिरस्य 10 दिनेषु कथं वक्तव्या तस्य विषये एतत् चलचित्रणम् अस्ति। अधुना कच्छपशशकस्य कथा पञ्चमे दिने अस्माभिः कथं कथितव्या अहं वदामि। वने एकः शशकः वसति स्म। वने एकः शशकः वसति स्म। तस्य समीपे कच्छपमित्रं वसति स्म। प्रतिदिनं शशकः मित्रेण सह भ्रमणं करोति। प्रतिदिनं शशकः मित्रेण सह भ्रमणं करोति। मित्रेण विना कुत्रापि न गच्छति। मित्रेण विना कुत्रापि न गच्छति। एकस्मिन् दिने किम् अभवत्? एकस्मिन् दिने किम् अभवत्? शशकः पर्वतस्य पृष्ठतः एकम् उत्तमं वृक्षं दृष्टवान्। सः उक्तवान्, तत्र मम भ्रातृगृहम् अस्ति। तत्र मम भ्राता निवसति। भ्रातृगृहे एकः उत्तमः वृक्षः अस्ति। तस्य फलं मधुरम् अस्ति। यदा सायङ्कालं भवति तदा अहं गच्छामि। यदा सायङ्कालं भवति तदा अहं गच्छामि। फलं खादित्वा पुनः आगच्छामि अत्र। फलं खादित्वा पुनः अत्र आगच्छामि। कच्छपः वदति, अहं फलम् इच्छामि, मधुरम् अस्ति अतः इच्छामि। शशकः वदति, अस्तु। तत्र एका कृष्णाधेनुः अस्ति। तत्र एका कृष्णाधेनुः अस्ति। तत्र एका धेनुः अस्ति। तस्य वर्णः कृष्णः अस्ति। कृष्णधेनुतः अहं गच्छामि, भवान् अपि गच्छतु, स्पर्धां कुर्मः। कः प्रथमं गच्छति तत् पश्यामः। कच्छपः कृष्णधेनुतः प्रारम्भं करोति। शशकः कृष्णधेनुतः प्रारम्भं करोति। शशकः मध्ये मध्ये निद्रां करोति। कच्छपः चलति। शशकः मध्ये मध्ये विरामं कृत्वा पुनः धावति। कच्छपः मध्ये मध्ये विरामं न कृत्वा धावति। कच्छपः शशकस्य भ्रातृगृहं गच्छति। कच्छपः पश्यति, शशकः न आगतवान्, अहं विजयी, अतः अहं फलं खादामि। शशकः विरामं कृत्वा तस्य भ्रातृगृहम् आगतवान्। सः दृष्टवान्, कच्छपः फलं खादितवान्, अहं विलम्बेन आगतवान्। अतः सः उक्तवान्, आगामिसप्ताहे अहं पुनः आगमिष्यामि, फलं खादिष्यामि। आगामिसप्ताहे अहं पुनः आगमिष्यामि, फलं खादिष्यामि। धन्यवाद। षष्ठे दिने एषा एव कथा कथं वदनीया तस्य विषये अग्रिमं चलचित्रणं वयं करिष्यामः। धन्यवादः।